ऋणमोचन अंगारकैस्तोत्रम् श्रीरस्तु श्रीपरमात्मने नमः। अथ ऋणग्रस्तस्य ऋणविमोचनार्थम् अंगारकैस्तोत्रम्। स्कन्द उवाच। ऋणग्रस्तनराणां तु ऋणमुक्तिः कथं भवेत्? ब्रह्मोवाच। वक्ष्येऽहं सर्वलोकानां हितार्थं हितकामदम्। अस्य श्री अंगारकमहामन्त्रस्य गौतमऋषिः अनुष्टुप् छन्दः। अंगारको देवता। मम ऋणविमोचनार्थे अंगारकमन्त्रजपे विनियोगः। ध्यानम्। रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायो सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः। अंगारकमहीपुत्र भगवन् भक्तवत्सल। नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः। ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन्। एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत्। महतीं श्रियमाप्नोति धनदेन समो भवेत्। भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति। मूलमन्त्रः। अंगारकमहीपुत्र भगवन् भक्तवत्सल। नमस्तेस्तु महाभाग ऋणमाशु विनाशय। अर्घ्यं। भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः। ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। ध्यानम्। रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः। मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः। स्थिरासनो महाकायो सर्वकामफलप्रदः। लोहितो लोहिताक्षश्च सामगानां कृपाकरः। धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः। अंगारको यमश्चैव सर्वरोगापहारकः। सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः। एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः। अंगारकमहीपुत्र भगवन् भक्तवत्सल। नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय। रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा। एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः। ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन्। एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत्। महतीं श्रियमाप्नोति धनदेन समो भवेत्। भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति। मूलमन्त्रः। अंगारकमहीपुत्र भगवन् भक्तवत्सल। नमस्तेस्तु महाभाग ऋणमाशु विनाशय। अर्घ्यं। भूमिपुत्र महातेजः स्वेदोद्भव पिनाकिनः। ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। ध्यानम्। रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः।
मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभाग ऋणमाशु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः
मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमासु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमासु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमासु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमासु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमासु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि
गृहाणार्घ्यं नमोऽस्तु ते। ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमाशु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा एकविंशतिनामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अङ्गारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अङ्गारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमाशु विनाशय अर्घ्यं भूमिपुत्रमहातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मङ्गलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अङ्गारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः
अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा 21 नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमाशु विनाशय अर्घ्यं भूमिपुत्र महातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते ध्यानं रक्तमाल्याम्बरधरः शूलशक्तिगदाधरः चतुर्भुजो मे सगतो वरदश्च धरासुतः मंगलो भूमिपुत्रश्च ऋणहर्ता धनप्रदः स्थिरासनो महाकायो सर्वकामफलप्रदः लोहितो लोहिताक्षश्च सामगानां कृपाकरः धरात्मजः कुजो भौमो भूमिदो भूमिनन्दनः अंगारको यमश्चैव सर्वरोगापहारकः सृष्टेः कर्ता च हर्ता च सर्वदेवैश्च पूजितः एतानि कुजनामानि नित्यं यः प्रयतः पठेत् ऋणं न जायते तस्य श्रियं प्राप्नोत्यसंशयः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमोऽस्तु ते ममाशेषं ऋणमाशु विनाशय रक्तगन्धैश्च पुष्पैश्च धूपदीपैर्गुणोदनैः मङ्गलं पूजयित्वा तु मङ्गलाहनि सर्वदा 21 नामानि पठित्वा तु तदन्तिके ऋणरेखा प्रकर्तव्या अंगारेण तदाग्रतः ताश्च प्रमार्जयेन्नित्यं वामपादेन संस्मरन् एवं कृतेन सन्देहः ऋणान्मुक्तः सुखी भवेत् महतीं श्रियमाप्नोति धनदेन समो भवेत् भूमिं च लभते विद्वान् पुत्रानायुश्च विन्दति मूलमन्त्रः अंगारकमहीपुत्र भगवन् भक्तवत्सल नमस्तेस्तु महाभागा ऋणमाशु विनाशय अर्घ्यं भूमिपुत्र महातेजः स्वेदोद्भवपिनाकिनः ऋणार्थस्त्वां प्रपन्नोऽस्मि गृहाणार्घ्यं नमोऽस्तु ते। इस मंत्र से गंधाक्षत पुष्प डालकर भगवान भौम को आप अर्घ दें। अर्घ देने के बाद क्षमा प्रार्थना कर लें। इस प्रकार से ऋण मोचन अंगारक स्तोत्र संपूर्ण हुआ। आप इसका पाठ अवश्य श्रवण करें। इसी प्रकार के वीडियो देखने के लिए चैनल को भी सब्सक्राइब करें, वीडियो शेयर करें। आगामी वीडियो की सूचना पाने के लिए बेल आइकन के बटन को अवश्य दबाएं। मिलते हैं एक अगले वीडियो में। हर हर महादेव।